श्रीगुरुभ्यो नमः। आदित्यहृदयं 1 to 10 श्लोकास्। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य अब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य अब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य अब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्य
हृदयं हृदयं पुण्यं पुण्यं सर्वशत्रु सर्वशत्रु विनाशनं विनाशनं जयावहं जयावहं जपे नित्यं जपे नित्यम् अक्षय्यं अक्षय्यं परमं शिवं परमं शिवम् आदित्य आदित्य हृदयं हृदयं पुण्यं पुण्यं सर्व सर्व शत्रु शत्रु विनाशनं विनाशनं जयावहं जयावहं जपे नित्यं जपे नित्यम् अक्षय्यं अक्षय्यं परमं शिवं परमं शिवम् आदित्य हृदयं पुण्यं आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं सर्वशत्रुविनाशनं जयावहं जयावहं जपे नित्यं जपे नित्यम् अक्षय्यं परमं शिवम् अक्षय्यं परमं शिवम् सर्वमङ्गल सर्वमङ्गल माङ्गल्यं माङ्गल्यं सर्वपाप सर्वपाप प्रणाशनं प्रणाशनम् चिन्ता चिन्ता शोकप्रशमनं शोकप्रशमनम् आयुर्वर्धनम् आयुर्वर्धनम् उत्तमम् उत्तमम् सर्वमङ्गल सर्वमङ्गल माङ्गल्यं माङ्गल्यं सर्वपाप सर्वपाप प्रणाशनं प्रणाशनम् चिन्ताशोकप्रशमनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् आयुर्वर्धनमुत्तमम् सर्वमङ्गलमाङ्गल्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं रश्मिमन्तं समुद्यन्तं समुद्यन्तं देवासुर देवासुर नमस्कृतं नमस्कृतम् पूजयस्व पूजयस्व विवस्वन्तं विवस्वन्तं भास्करं भास्करं भुवनेश्वरं भुवनेश्वरम् रश्मिमन्तं रश्मिमन्तं समुद्यन्तं समुद्यन्तं देवासुर देवासुर नमस्कृतं नमस्कृतम् पूजयस्व पूजयस्व विवस्वन्तं विवस्वन्तं भास्करं भास्करं भुवनेश्वरं भुवनेश्वरम् रश्मिमन्तं समुद्यन्तं रश्मिवन्तं समुद्यन्तं रश्मिमन्तं समुद्यन्तं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं पूजयस्य विवस्वन्तं पूजयस्व विवस्वन्तं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं भास्करं भुवनेश्वरम् सर्व
सर्व देवात्मको देवात्मको ह्येष ह्येष तेजस्वी तेजस्वी रश्मिभावनः रश्मिभावनः एष एष देवासुरगणान् देवासुरगणान् लोकान् लोकान् पाति पाति गभस्तिभिः गभस्तिभिः सर्वदेवात्मको सर्वदेवात्मको ह्येष ह्येष तेजस्वी तेजस्वी रश्मि रश्मि भावनः भावनः एष एष देवासुरगणान् देवासुरगणान् लोकान् लोकान् पाति पाति गभस्तिभिः गभस्तिभिः सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष तेजस्वी तेजस्वी रश्मिभावनः रश्मिभावनः एष देवासुरगणान् एष देवासुरगणान् लोकान् पाति गभस्तिभिः लोकान् पाति गभस्तिभिः एष एष ब्रह्मा च ब्रह्मा च विष्णुश्च विष्णुश्च शिवः शिवः स्कन्दः स्कन्दः प्रजापतिः प्रजापतिः महेन्द्रो महेन्द्रो धनदः धनदः कालो कालो यमः सोमो यमः सोमो ह्यपाम्पतिः ह्यपाम्पतिः एष एष ब्रह्मा च ब्रह्मा च विष्णुश्च विष्णुश्च शिवः शिवः स्कन्दः स्कन्दः प्रजापतिः प्रजापतिः महेन्द्रो महेन्द्रो धनदः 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 कालो कालो यमः सोमो यमः सोमो ह्यपाम्पतिः पतिः एष ब्रह्मा च विष्णुश्च एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः यमः सोमो ह्यपाम्पतिः पितरो पितरो वसवः साध्या वसवः साध्या ह्यश्विनो ह्यश्विनो मरुतो मरुतो मनुः मनुः वायुर्वह्नि वह्नि प्रजाप्राणा प्रजाप्राणा ऋतुकर्ता ऋतुकर्ता प्रभाकरः प्रभाकरः पितरो पितरो वसवः साध्या वसवः साध्या ह्यश्विनो ह्यश्विनो मरुतो मनुः वायुर्वह्नि वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः
पितरो पितरो वसवः साध्या वसवः साध्या ह्यश्विनो ह्यश्विनो मरुतो मरुतो मनुः मनुः वायुर्वह्नि वह्नि प्रजा प्रजा प्राणा प्राणा ऋतुकर्ता ऋतुकर्ता प्रभाकरः प्रभाकरः पितरो वसवः साध्या पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः ह्यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा प्रजा प्राणा ऋतुकर्ता प्रभाकरः ऋतुकर्ता प्रभाकरः आदित्यः आदित्यः सविता सविता सूर्यः सूर्यः खगः खगः पूषा पूषा गभस्तिमान् गभस्तिमान् सुवर्णसदृशो सुवर्णसदृशो हिरण्यरेता हिरण्यरेता दिवाकरः दिवाकरः आदित्यः सविता आदित्यः सविता सूर्यः सूर्यः खगः खगः पूषा पूषा गभस्तिमान् सुवर्ण सदृशो हिरण्यरेता दिवाकरः आदित्यः सविता सूर्यः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर् हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्यामब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः।